वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति पंचदश पत्रं वर्तते नागेशोपाध्याय प्रणीत वैयाकरण सिद्धांत लघुमंजूषाम् आश्रित्य तत्र पंचमी विभक्त्यर्थ विचारे भीत्रार्थानां भयहेतुः इति सूत्रार्थ विचारः अस्मिन् पाठे क्रियते। अस्य पाठस्य मुख्याः अंशाः भवन्ति प्रस्तावना, उपोद्घातः, सूत्रस्य लघु व्याख्यानं, नागेशोपाध्यायरीत्या प्रकृत सूत्रार्थ विचारः, गदाधर भट्टाचार्य मत निरूपणं, तस्य मतस्य निराकरणं, महाभाष्यरीत्या सूत्र प्रत्याख्यान प्रकारः, वारणार्थानामीप्सितः इति सूत्रेण अस्य न गतार्थता ततः पाठस्य सारः इत्येते अंशाः अत्र प्रधानतया विचार्यन्ते। अतीते पाठे अपादानस्य त्रैविध्यमुक्तं। यथा निर्दिष्टविषयं किञ्चित् उपात्तविषयं तथा अपेक्षितक्रियं चेति त्रिधापादानमुच्यते इति। तत्र उदाहरणान्यपि निर्दिष्टानि प्रोक्तानि। यथा निर्दिष्टविषयस्य अपादानस्य उदाहरणं वृक्षात् पर्णं पतति, उपात्त विषयस्य अपादानस्य उदाहरणं वलाहकाद् विद्योतते विद्युत्, अपेक्षितक्रियस्य अपादानस्य उदाहरणं कुतो भवान् पाडलिपुत्रात् इति। ततः घटाद् भिन्नः इत्यत्र अन्याराद् इत्यादिना सूत्रेण पंचमी विभक्तिः न, किन्तु ध्रुवोपाये अपादानम् इति सूत्रेण घटस्य अपादानता तन्निमित्तिका अपादाने पंचमी इति च निरूपितम्। तदनन्तरं जुगुप्सा विराम प्रमादार्थान् उपसंख्यानम् इति वार्तिकस्य प्रत्याख्यानं, महाभाष्योक्तरीत्या तस्य वार्तिकस्य प्रत्याख्यान प्रकारश्च अतीते पाठे अस्माभिः चर्चिताः। सम्प्रति एतत् पाठसम्बद्धतया उपोद्घातरूपेण स्तोकमिव उच्यते। अष्टाध्याय्याम् अपादानसंज्ञा विधायकानि सूत्राणि सन्ति अष्टौ। यथा ध्रुवमपाये अपादानं, भीत्रार्थानां भयहेतुः, पराजे रसोढः, वारणार्थानाम् ईप्सितः, अंतर्धौ येनादर्शनमिच्छति, आख्यातोपयोगे, जनिकर्तुः प्रकृतिः, भुवः प्रभवः इत्येवम् अपादानसंज्ञा विधायकानि सूत्राणि अष्टौ सन्ति। अतीते पाठे ध्रुवमपायेपादानमिति सूत्रस्य विचारः प्रस्तुतः। सम्प्रति द्वितीयस्य सूत्रस्य विचारः अत्र करिष्यते। भीत्रार्थानां भयहेतुः। अष्टाध्याय्यां प्रथमाध्यायस्य चतुर्थे पादे पंचविंशतितमम् इदं सूत्रम्। अत्र कारके इति सूत्रम् अधिक्रियते। एवं ध्रुवमपाये अपादानम् इति सूत्रात् अपादानम् इति च पदम् अनुवर्तते। भीश्च त्राश्च भीत्रौ, भीत्रौ अर्थौ येषां ते भीत्रार्थाः तेषां भीत्रार्थानाम् इत्येवम् इतरेतरयोगद्वन्द्वगर्भित
षष्ठी तत्पुरुष समास गर्भित तद्धित वृत्तिः। अत्र संपदादिभ्यः क्विप् इति ङिभि भये इति धातोः तथा त्रयीङ् पालने इति च धातोः क्विप् प्रत्ययः विधीयते भावे अर्थे। तथा च भी इत्यस्मात् क्विप् प्रत्यये कृते स च सर्वलोपि। कथं? पकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा, ककारस्य लशक्वद्धिते इति सूत्रेण इत्संज्ञा, इकारस्य उपदेशे अजननास् इति सूत्रेण इत्संज्ञा, तस्य लोपः इति सूत्रेण त्रयाणाम् येषाम् इत्संज्ञकानां पकार ककार इकाराणां लोपः इदानीं वकार मात्रम् अवशिष्टः। तस्य च वकारस्य वेरपृक्तस्य इति सूत्रेण लोपे कृते सति अविद्यमान प्रत्ययः अप्रत्ययः नाम प्रत्ययः अत्र न श्रूयते। एतावता भावे अर्थे क्विप्रत्ययः इत्युक्तं। तथा च भीः नाम भयम् इत्यर्थः। त्राः नाम रक्षणं, भीः भियौ भियः ईकारान्त स्त्रीलिंग शब्दः, आकारान्तः पुंलिंग शब्दः विश्वपाः विश्वपौ विश्वपाः इतिवत् त्राः त्रौ त्राः। एतावत् भीः नाम भयं, त्राः नाम रक्षणं, तदर्थकाः नाम भयार्थकाः रक्षणार्थकाश्च ये धातवः भवन्ति इत्यर्थः। एवं स्थिते एतावत्पर्यन्तं भीत्रार्थानाम् इत्यत्र विवरणं दत्तं। भयहेतुः इति पदं, भयस्य हेतुः भयहेतुः इति षष्ठी तत्पुरुषः। तथा च भयार्थकानां धातूनां त्राणार्थकानां च धातूनां योगे भयहेतुः यः सः अपादान संज्ञको भवति इत्यर्थः। उदाहरणं चोरात् बिभेति, चोरात् त्रायते। नाम भीधातोः उदाहरणं भवति चोरात् बिभेति, त्रयीङ् धातोः उदाहरणं भवति चोरात् त्रायते। यदा अपादान संज्ञा भवति अनेन सूत्रेण अपादाने पंचमी इति सूत्रेण पंचमी विभक्ति। इदानीं प्रश्नः, कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इति श्रीमद् रामायणे वाल्मीकिप्रणीते बालकाण्डे अयं श्लोकः श्रूयते। कस्य बिभ्यति देवाश्च। अत्र बिभ्यति भीधातोः प्रयोगः वर्तते। यथा चोराद् बिभेति इत्यत्र प्रकृतसूत्रेण अपादानत्वमुक्तं तन्निमित्तिका पंचमी च प्रवृत्ता, तद्वत् श्रीमद् रामायणेपि कस्माद् बिभ्यति देवाश्च इति किं शब्दात् पंचम्या भाव्यं किल इति प्रश्नः। समाधानमुच्यते, भोः कस्य इत्यस्य संयोगे अन्वयः न तु भये, अतः संयोगे अन्वयेन भयहेतुत्वं नास्ति किं शब्दवाच्यस्य इति हेतोः तत्र भयहेतुत्वाभावात् अपादानत्वं न, अपादानत्वाभावे पंचमी च न प्रवर्तते। अतः कस्य बिभ्यति इति प्रयोगः युज्यते एव। तदुपरि शंका, सत्यं भोः भवता किमुक्तं कस्य इत्यस्य संयोगे एव अन्वयः अस्ति, भयहेतुत्वं तस्य नास्ति इति हेतोः इत्युक्तं। तर्हि
संयोगस्य भयहेतुत्वात् अपादानता स्यात्। नाम किं शब्दवाच्यस्य भयहेतुत्वं नास्ति किन्तु संयोगस्य, तर्हि संयोगस्य भयहेतुत्वात् अपादानतायां पंचम्यां च तर्हि संयोगस्य तत्र अपादानता स्यात् किल इति चेत् परत्वात् अधिकरणता। तत्र कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इति वर्तते। तर्हि संयुगे इत्यत्र अपादानतया भाव्यं पंचम्या भाव्यम् इत्युक्ते सत्यं। बहुदुक्तरीत्या एतत् सूत्रानुसारेण अपादानता प्राप्ता एवं अधिकरणता च प्राप्ता। कथम्? आधारोऽधिकरणमिति। तदानीम् अपादानम् उत्तराणि कारकाणि बाधन्ते इति नियमानुसारेण अपादानतां प्रबाध्य विप्रतिषेधे परं कार्य परत्वाद् अधिकरणतायां सप्तम्यधिकरणितसूत्रेण सप्तमीविभक्तिः प्रवर्तते, अतो न दोषः इति अयमाक्षेपः वारितः। तदनन्तरं व्याघ्रं पश्यति इति प्रयोगः। नाम बालकः व्याघ्रं पश्यति। अत्र व्याघ्रः भयहेतुः इत्यत्र नास्ति शङ्का। एतावत् किं जातं? व्याघ्रस्य भयहेतुत्वेपि पश्यति इत्यत्र दृशिर् प्रेक्षणीयो धातुः वर्तते, स तु भीत्रार्थकः नास्ति इति हेतोः अत्र अपादानत्वं न, किन्तु कर्मसंज्ञा तन्निमित्तिका कर्मणि द्वितीया च व्याघ्रं पश्यति इत्येव भवति, न तु व्याघ्रात् पश्यति। तदेव अत्र उच्यते। अत्र कर्मसंज्ञया बाधितत्वात् अपादानतायाः न प्रसक्तिः इति तु न। कर्मत्व अविवक्षायां प्राप्ता षष्ठी तां बाधित्वा प्राप्त अपादानवारणाय इदम्। अत्रयमाशयः कर्मसंज्ञया बाधितत्वात् अपादानतायाः न प्रसक्तिः इति वक्तुं शक्यते। नाम तस्य आशयः कः इत्युक्ते सूत्रे इदानीं किमुक्तं? व्याघ्रं पश्यति इत्यत्र व्याघ्रस्य भयहेतुत्वे भीत्रार्थकत्व अभावात् आपादानता। तथा किमर्थं वक्तव्यं? यद्यपि नाम अत्र भयहेतुः इत्येवं रीत्या मास्तु, कर्मसंज्ञा प्राप्नोति, परत्वात् अपादानता च प्राप्नोति, परत्वात् कर्मसंज्ञा इति वक्तुं शक्यते किल इति चेत् सत्यं भोः, किन्तु कर्मत्व अविवक्षायां षष्ठी प्राप्नोति। तां षष्ठीं बाधित्वा पुनः अपादानसंज्ञाद्वारा पंचम्याः साधनार्थम् अत्र इदं भयहेतुग्रहणम् आवश्यकमेव इति। इदानीम् एतावत्पर्यन्तं भीत्रार्थानां भयहेतुसूत्रस्य लघुव्याख्यानं कृतं। सम्प्रति मञ्जूषारीत्या एतत् सूत्रार्थं किञ्चित् विचारयामः। चोरात् बिभेति त्रायते वा। अनिष्टज्ञानं भयम्, अनिष्टपरिहारः त्राणम्, अनिष्टहेतुः अपादानम्। भीत्रार्थानां भयहेतुः इति सूत्रात् चोरापादानक अनिष्टज्ञानं तदपादानक अनिष्टपरिहारः इति बोधः। सूत्रे भयहेतुः इत्यस्य भय एकदेश अनिष्टहेतुरित्यर्थः इति नागेशोपाध्यायस्य पंक्तयः। इदानीम् एतासां पंक्तीनाम् अर्थं विचारयामः। त्रयीङ् पालने पूर्वमुक्तं चोरात् त्रायते नाम देवदत्तम् इत्यर्थः। कश्चन यज्ञदत्तः कंचन देवदत्तं नाम देवदत्ताख्यं पुरुषं चोरात् त्रायते। भीधात्वर्थः अत्रारभ्य किञ्चित् जागृते विलोक्यताम्। भीधात्वर्थः कः इत्युक्ते अनिष्टज्ञानं।
त्रयीं धात्वर्थः कः अनिष्टपरिहारः तत्र धात्वर्थे वर्तते बिभेति इत्युक्ते तस्य अनिष्टज्ञानं तत्र वर्तते त्रायते इत्युक्ते अनिष्टपरिहारः वर्तते एतावता अनिष्टपरिहारानुकूलव्यापारः त्रयीं धात्वर्थः अनिष्टपरिहाररूपफलाश्रयत्वेन देवदत्तादीनां कर्मत्वं सिद्ध्यति नाम अनिष्टं किम् इत्युक्ते अग्रे आयाति त्रयीं धात्वर्थः अनिष्टपरिहारः यदि कश्चन चोरः एनं देवदत्तं पश्यति चेत् अनिष्टं भवेत् अतः अनिष्टपरिहाररूपं यत् फलं तस्य फलस्य आश्रयत्वेन देवदत्तः कर्म भवति तेन कर्मणि द्वितीय अनिष्टपरिहाररूप फलानुकूलव्यापारस्य आश्रयः भवति यज्ञदत्तादिः तस्य कर्तृसंज्ञा एवं त्राणं नाम बाधकेभ्यः जनेभ्यः रक्षणं त्राणम् इत्युच्यते त्रायते इत्युक्ते बाधकेभ्यः जनेभ्यः रक्षति इत्यर्थः अत्र अनिष्टहेतुः चोरः अनिष्टं नाम सर्वत्रानुगतं दुःखमेव अनिष्टं नाम एकैकस्मिन् वाक्ये अथवा एकैकस्मिन् उदाहरणे एकैकं भवति किन्तु सर्वत्रापि अनुगतम् अनिष्टं किञ्चित् वर्तते वा इत्युक्ते वर्तते तच्च दुःखमेव भीः पूर्वमुक्तं नाम भयम् इत्यर्थः त्राः नाम रक्षणं सम्पदादिभ्यः विभक्तव्यः भीत्रौ नाम भयरक्षणे भयञ्च रक्षणञ्च भयरक्षणे अर्थौ येषां ते भीत्रार्थाः तेषाम् किमर्थमिदानीं पुनः उक्तम् इत्युक्ते कैयटः वदति भयं नाम आकुलीभावः त्राणं नाम अनर्थप्रतिघातः कारकशेषत्वात् षष्ठ्यां प्राप्तायां नाम चोरस्य बिभेति चोरस्य त्रायते इत्येवं शेषत्वविवक्षायां षष्ठीशेष इति सूत्रेण षष्ठीविभक्तिः प्राप्ता तदपवादतया अनेन सूत्रेण अपादानसंज्ञा विधीयते किञ्च हेतौ इति सूत्रेण हेत्वर्थे तृतीया अपि प्राप्ता तस्याः अपि इयम् अपवादानसंज्ञा एतावत् किं जातं षष्ठीशेष इति सूत्रेण प्राप्तायाः षष्ठ्याः हेतौ इति सूत्रेण प्राप्तायाः तृतीयायाश्च अपवादत्वेन इयम् अपादानसंज्ञा आरब्धा एवञ्च सूत्रार्थः एवं भवति भयार्थानां त्राणार्थानां वा प्रयोगे भयहेतुः अपादानम् चोर अपादानकमनिष्टज्ञानं चोरापादानक अनिष्टपरिहारः क्रमेण नाम चोराद्विभेति इत्यत्र चोरापादानकमनिष्टज्ञानं चोरात्रायते इत्यत्र चोरापादानक अनिष्टपरिहारः अत्र शंका अनिष्टज्ञानं भयं चेत् तद्ज्ञानस्य हेतुः आत्ममनस्संयोगः भवद्भिः किमुक्तम् अनिष्टज्ञानं भयम् इत्युक्तम् इदानीं तस्य अनिष्टज्ञानस्य हेतुर्भवति ज्ञानस्य हेतु आत्मनस्संयोगः सः अपादानसंज्ञकः स्यात् इति शंका समाधान उच्यते भयं नाम अनिष्टज्ञानम् अनिष्टज्ञानम् इति पदार्थे एकदेशः अनिष्टं नाम दुःखम् इदानीम् एतद् धातुद्वयसाधारण्येन दुःखहेतुः चोरः अपादानं भवति
एतावत् किं जातम् अत्र समाधाने इदमागतम् अनिष्टज्ञानम् इत्यत्र एकदेशः स्वीक्रियते। एकदेशः नाम अनिष्टज्ञानम् इत्युक्ते पदद्वयसमुदायः। अनिष्टम् इत्येकपदं ज्ञानमित्यपरं पदम् अनयोर्द्वयोः पदयोः समाहारे अनिष्टज्ञानम्। अनिष्टं नाम दुःखम्। एतत् किं जातम् एतद्धातुद्वयसाधारण्येन दुःखहेतुः चोरः अपादानं भवति इत्येव उच्यते। न तु तद् ज्ञानहेतुः आत्ममनस्संयोगः। भवदुक्तं सत्यम्। अनिष्टज्ञानस्य हेतुत्वं स्वीक्रियते चेत् आत्ममनस्संयोगस्य अपादानत्वं स्यात्। किन्तु अस्माभिः ज्ञानस्य हेतुता न स्वीक्रियते इति हेतोः आत्ममनस्संयोगस्य अपादानता नास्ति। अतः अनिष्टहेतुरपादानम् इति युज्यते। एतत् अनिष्टज्ञानस्य यो हेतुः सः अपादानमिति न, किन्तु अनिष्टस्य हेतुः इति वक्तव्यम् इति। इदानीं व्युत्पत्तिवादे गदाधरभट्टाचार्याः एतत् सूत्रस्य व्याख्यानं कृतवन्तः। तत्रापि चोराद्बिभेति इत्यादिकम् उदाहरणं विचारितम्। तत्र कश्चन प्रश्नः कृतः, भोः कण्टकात् आत्मानं रक्षति, कण्टकादितः दुःखं न प्रसिद्धमेव, तादृश दुःख निवृत्त्यनुकूल व्यापारार्थक धातु योगे कथम अपादानता, यज्जन्यं दुःखं कस्यापि न प्रसिद्धं तत्र कंटकादीनां कथम अपादानत्वं। तस्य प्रश्नः कः इत्युक्ते, यथा चोरात् बिभेति चोरात्र इति वर्तते, कंटकात् आत्मानं रक्षति इति प्रयोगः अस्ति। अत्र कंटकादितः दुःखं प्रसिद्धमेव नास्ति। एतावत् तादृश दुःखं प्रसिद्धं चेत् दुःख निवृत्त्यनुकूल व्यापारार्थक धातु योगे अपादानं कथं भवति। यज्जन्यं दुःखं कस्यापि न प्रसिद्धं कथं कंटकादीनाम् अपादानता। तत्र समाधानम् उक्तं, यन्निष्ठ स्वदुःखोपधायक व्यापार विरहानुकूल व्यापारः तत् अपादानकं स्वकर्मक रक्षणम् इत्यर्थः इति वक्तव्यम्। नाम कंटकादात्मानं रक्षति इति प्रयोगः एवं रीत्या अस्माभिः समर्थनीयः भवति। यन्निष्ठ स्वदुःखोपधायक व्यापार विरह इत्युक्ते व्यापार अभाव, व्यापाराभावानुकूल व्यापारः तदपादानकं स्वकर्मकं रक्षणमित्यर्थः इति वक्तव्यम् इति। गदाधरमताचार्य इत्यनेन स्वर्णयः क्रियते। यन्निष्ठः इत्युक्ते कंटकनिष्ठः, स्वदुःखोपधायकः व्यापारः इत्युक्ते उपधायकः नाम जनकः इत्यर्थः। स्वदुःखजनक वेदनरूपः व्यापारः, तादृश व्यापार निवृत्त्यनुकूलः व्यापारः इत्युक्ते अपसरणादिरूपः व्यापारः एव। तदपादानकं नाम कंटकाद्यपादानकं स्वकर्मक रक्षणं तत्र अस्ति इति। तादृश त्राणार्थक रक्षधातु योगेन अनिष्ट जनक कंटकादेः अपादानत्वं प्राप्नोत्येव इति गदाधरमते समन्वयः। अत्र नागेशोपाध्यायः वदन्ति, भोः यज्जन्यं भयमेव न प्रसिद्धं तत्र पंचमी विभक्तिः न भवत्येव, तस्याः इष्टत्वे तु हेतुत्व आरोपेण सा। न वस्तुतः अयं प्रयोगः न प्रसिद्ध एव इति। यज्जन्यम् इत्युक्ते कंटकजन्यं भयमेव न प्रसिद्धं तत्र पंचमी न भवत्येव। तस्याः इत्युक्ते पंचमी विभक्तेः इष्टत्वे तु
हेतुत्व आरोपेण इत्युक्तं। वस्तुतः तत्र हेतुत्वमपि नास्ति, किन्तु हेतुत्व आरोपेण सा नाम पंचमी विभक्तिः। एवम् आरोपः कुत्राप्यस्ति वा इत्युक्ते अन्यत्रापि एतादृशारोपः अस्ति। यथा अंतरिक्षे न जुहोति, परमाणुं न पश्यति इत्यादावपि आरोपः स्वीकृतः। आरोपितस्यैव तत्र निषेधः, आरोपितस्यैव बोधः, तद्वत् प्रकृतेऽपि आरोपेण हेतुत्व आरोपेण पंचमी साधनीया। अस्य विवरणमेवमस्ति। गदाधरमतम् अत्र निराक्रियते। यज्जन्यं नाम कंटकादिजन्यं, न प्रसिद्धं नाम भयमेव न प्रसिद्धम् इत्युक्ते नाम तादृशप्रयोगाभावात् पंचमी न भवत्येव। यदि प्रयोगः नाम कंटकात् आत्मानं रक्षति इति प्रयोगः, तर्हि हेतुत्व आरोपेण विभाषा गुणे अस्त्रियाम् इति सूत्रेण पंचमी विभक्तिर्वक्तव्या। एवमेव क्वचित् अंतरिक्षे न जुहोति, परमाणुं न पश्यति इति प्रयोगेष्वपि अधिकरणत्वं कर्मत्वं च आरोपितमेव इति। अंतरिक्षे न जुहोति इत्युक्ते होमस्य कथंचिदपि अंतरिक्षम् अधिकरणं भवितुं नार्हति। एवं परमाणुं न पश्यति इत्युक्ते दर्शनश्रयः कथंचिदपि परमाणुः न भवति। यदि होमाधिकरणम् अंतरिक्षं भवति चेत् तदानीम् अधिकरणत्वं प्राप्तं अंतरिक्षे न जुहोति। एवमेव दर्शनस्य परमाणुः आश्रयः भवति चेत् तदानीं प्रयोगः स्यात्। किन्तु आरोपितम् अत्र अधिकरणत्वम्, आरोपितं कर्मत्वम् इति हेतोः अंतरिक्षे न जुहोति, परमाणुं न पश्यति इत्यत्रापि यथा आरोपितम् अधिकरणत्वम्, एवमेव अधिकरणत्वाभावोऽप्यारोपितः। कर्मत्वस्य विषयेपि एवमेव। अन्यथा तदेव उच्यते अंतरिक्षे होमाधिकरणत्वस्य परमाणु दर्शनकर्मत्वस्य च सुतराम् असंभवेन तादृशप्रयोग असङ्गतिः। किन्तु प्रयोगाः तत्र समर्थिताः। कथं समर्थिताः इत्युक्ते आरोपितम् अधिकरणत्वम् आश्रित्य अंतरिक्षे न जुहोति इति प्रयोगः साध्यते। एवम् आरोपितं कर्मत्वं समाश्रित्य परमाणुं न पश्यति प्रयोगः साध्यते। इति यथा तत्र उक्तं नाम आरोपितम् अधिकरणत्वम् आरोपितं कर्मत्वं च आदाय प्रकृतेऽपि कंटकात् आत्मानं रक्षति इत्यत्रापि आरोपितं हेतुत्वम् आदाय अत्र विभाषा गुणे स्त्रियामिति सूत्रेण पंचमी विभक्तिः वक्तुं शक्यते, न तु प्रकृतसूत्रेण नाम भीत्रार्थानां भयहेतु इति सूत्रेण अपादानत्वम् अत्र नास्त्येव। भाष्यात्तु नाम वस्तुतः इदं सूत्रं भाष्ये प्रत्याख्यातं। सा प्रत्याख्यानरीतिः अत्र नागेशोपाध्यायैः लघुमञ्जूषायाम् एवं प्रदर्शिता। भाष्यात्तु भयपूर्विका त्राणपूर्विका च निवृत्तिः निवर्तना च अनयोरर्थः। बुद्धिप्राप्तचोरापादानिका प्रत्यासत्या तद्भयपूर्विका निवृत्तिः, तदपादानिका अनिष्टपरिहारफलिका निवर्तना इति च बोधः इति लभ्यते। नाम भाष्यात्तु लभ्यते। चोरमध्यगतोऽपि तत्सम्पर्कफलवधादिनिवर्तनात् तेभ्यो निवर्तितः इत्युच्यते। एतद्विषयेऽपि हेतुत्व अपादानत्वादि विवक्षायां षष्ठी भवत्येवेति बोध्यम् इति मंजूषायां पंक्तयः। अत्र पूर्वमे उक्तम् इदं सूत्रं महाभाष्ये प्रत्याख्यातम् इति। तत्र भाष्यग्रन्थः
एवं वर्तते। अयं योगः शक्यो अवक्तुं कथं वृकेभ्यो बिभेति दस्युभ्यो बिभेति चोरेभ्यस्त्रायते दस्युभ्यस्त्रायते इति। यह तावद् वृकेभ्यो बिभेति दस्युभ्यो बिभेति इति। य एषः मनुष्यः प्रेक्षापूर्वकारी भवति स पश्यति। यदि मां वृकाः पश्यन्ति ध्रुवो मे मृत्युः इति। स बुद्ध्या सम्प्राप्य निवर्तते तत्र ध्रुवोपायेपादनम् इत्येव सिद्धम्। इत्युक्ते अयमाशयः भगवता भाष्यकृता किमुक्तं सूत्रस्य व्याख्यानं किञ्चिदव कृत्वा अयं योगः नाम इदं सूत्रम् अकर्तुं शक्यः नाम अनावश्यकः इत्यर्थः। भोः यदि इदं सूत्र न क्रियते अस्य सूत्रस्य उदाहरणत्वेन वृकेभ्यो बिभेति दस्युभ्यो बिभेति चोरेभ्यस्त्रायते दस्युभ्यस्त्रायते इत्यादीन उदाहरणानि सन्ति किल। तत्र वृक दस्यु चोरादीनां कथम् अपादानत्वं सूत्रस्य सत्वे तु भीत्रार्थानां भयहेतुः अपादानता सिद्ध्यति। किन्तु भवद्भिः किमुच्यते अयं योगः शक्यो अवक्तुम् इत्युच्यते इति चेत् समाधानमुक्तं भगवता पतञ्जलिना। इह तावत् वृकेभ्यो बिभेति दस्युभ्यो बिभेति इत्यत्र य एषः मनुष्यः प्रेक्षापूर्वकारी भवति स पश्यति। प्रेक्षा बुद्धिर्मनीषाधिषणाधिः प्रज्ञा शेमुषीमतिः प्रेक्षोपलब्धिश्चित्संवित् प्रतिप्रज्ञप्ति चेतनाः प्रेक्षा बुद्धिः इत्यर्थः। नाम बुद्धिपूर्वकं यः कार्यं करोति सः आलोचयति। किम् आलोचयति? यदि मां वृकाः पश्यन्ति वृकेभ्यो बिभेति यदि मां वृकाः पश्यन्ति ध्रुवो मे मृत्युः इति विचिन्त्य बुद्ध्या सम्प्राप्य न वृकान् प्रति ततः निवर्तते। एतत् किं जातं? बुद्धिपूर्वक संश्लेषः बुद्धिपूर्वकः विश्लेषश्च अत्र वर्तते विभागश्च वर्तते हेतोः ध्रुवोपायेपादानमिति सूत्रेणैव अत्र अपादानता सिद्ध्यति इति हेतोः इदं सूत्रं भाष्ये प्रत्याख्यातम्। एवम् एतावत्पर्यन्तं भेदात्वर्थविचारः कृतः। इह नाम अग्रे उदाहरणे चोरेभ्यस्त्रायते दस्युभ्यस्त्रायते इति तत्रापि पूर्वोक्तया रीत्या य एष मनुष्यः प्रेक्षापूर्वकारी सुहृद्भवति स पश्यति विचारयति। किमिति? यदि इमं चोराः पश्यन्ति ध्रुवम् अस्य वध बन्धनादि परिक्लेशाः इति सः बुद्ध्या सम्प्राप्य निवर्तयति तत्र ध्रुवोपायेपादानम् इत्येव सिद्धम्। इतः पूर्वं दस्युभ्यस्त्रायते चोरेभ्यस्त्रायते इत्यत्र निवर्तते इत्युक्तं स्वयं निवर्तते इति। अत्र तथा नास्ति। अन्यं कञ्चन पुरुषं निवर्तयति। कथं? यः एषः मनुष्यः इतः पूर्वमुक्तं प्रेक्षापूर्वकारी नाम कोऽर्थः? बुद्धिपूर्वकं यः तानि तानि कार्याणि करोति सः प्रेक्षापूर्वकारी। अतएव सः अन्यस्य सुहृच्च भवति। स पश्यति आलोचयति। यदि इमं नाम मम सुहृदं चोराः पश्यन्ति चेत् ध्रुवम् अस्य मम सुहृदः वध बन्धनादि परिक्लेशाः अनिवार्याः। अतः सः सुहृत् किं करोति? बुद्ध्या सम्प्राप्य निवर्तयति। नाम यदि एते चोराः तं पश्यन्ति चेत् तं गृह्णन्ति। यदा गृह्णन्ति कदाचित् अस्य बन्धनं वा भवेत् वधो वा भवेत् इति बुद्ध्या तत्र प्राप्नोति।
बुद्ध्या तन्निवर्तयति इति हेतोः अत्र बौद्धम् अपादानमादाय नाम बुद्धिपूर्वकः संयोगः बुद्धिपूर्वकविभागस्य अत्र स्वीकृतः। तेन वृक्षात् पर्णं पतति इत्यत्र तु पूर्वमुक्तं वास्तवं तत्र अपादम्, अत्र तु बुद्धिपूर्वकम् अपादानमादाय ध्रुवोपायेपादनसूत्रेणैव अत्र अपादानता तन्निमित्तका पंचमी च सिद्धा इति हेतोः इदं सूत्रं भाष्ये प्रत्याख्यातम्। सा प्रत्याख्यानरीतिरेव श्रीमता नागेशोपाध्यायेन वर्णिता। एवं स्थिते मंजूषायां द्वेधा बोधप्रकारः प्रोक्तः। यथा तत्र आद्यः प्रकारः भयपूर्विका त्राणपूर्विका च निवृत्तिः इति। तदानीं नाम भयपूर्विका त्राणपूर्विका च निवृत्तिः आद्यः बोधप्रकारः। तदानीं बुद्धिप्राप्तचोरापादानिका प्रत्यासत्या तद्भयपूर्विका निवृत्तिः इति बोधो भवति। द्वितीयः प्रकारः बोधप्रकारः कथमुक्तः? भयपूर्विका त्राणपूर्विका च निवर्तना इति। तदानीं नाम द्वितीय बोधप्रकारे बुद्धिप्राप्तचोरापादानिका अनिष्टपरिहारपूर्विका निवर्तना। अत्र किञ्चित् जागृत्या परिशीलयन्तु। बुद्धिप्राप्तचोरापादानिका प्रत्यासत्या तद्भयपूर्विका निवृत्तिः इत्युक्तम्। कदा? आद्ये बोधप्रकारे। द्वितीये कथं जातं? भयपूर्विका त्राणपूर्विका च निवर्तन। एतावत् उभयत्रापि बुद्धिप्राप्तचोरापादानिका तावत्पर्यन्तम् उभयत्र समानम्। अनन्तरं किं जातं? तद्भयपूर्विका निवृत्तिः तत्र उक्तम्। अत्र किम् उक्तम्? अनिष्टपरिहारपूर्विका निवर्तना इति। एवञ्च निवृत्त्यङ्गे भये भी इत्यादयः धातवः प्रयुक्तः। अतः उपात्तविषयम् इदमपादानं भवति इति। इदानीं भाष्यकारैः किमुक्तम्? ध्रुवोपायेपादमिति सूत्रेण अपादानत्वं संसाधि इदं सूत्रं प्रत्याख्यातं। सत्यं। तत्र अपादानं त्रिविधमुक्तं। कथं? निर्दिष्टविषयम् अपादानम्, उपात्तविषयम् अपादानम्, एवम् अन्यदुपादानं। तर्हि इदं कुत्र अन्तर्भवति इत्युक्ते उपात्तविषयम् इदम् अपादानं भवति इति। इदानीं प्रश्नः, सूत्रप्रत्याख्यानपक्षः न युज्यते। भवद्भिः किमुच्यते? भगवता भाष्यकृतं सूत्रं प्रत्याख्यानप्रकारः न युज्यते। कुतः? चोरादिभ्यः शब्देभ्यः षष्ठीवारणाय सूत्रम् आवश्यकमेव किल इति प्रश्नः। समाधानमुच्यते, एतत् सूत्रविषयेपि हेतुत्वस्य अपादानत्वस्य वा अविवक्षायां षष्ठी भवत्येव इति तद्वारणाय इत्यालोचन न युज्यते। भोः, षष्ठीवारणाय सूत्रम् इति षष्ठी वारयितुं न शक्यते। कुतः इत्युक्ते यदा अपादानत्वस्य विवक्षा नास्ति, हेतुत्वस्य विवक्षा नास्ति, तदानीम् अवश्यं तत्र षष्ठी भवत्येव इति हेतोः षष्ठी वारणार्थमिदं सूत्रम् इति यदालोचनं तत्र युज्यते। अनया रीत्या भीत्रार्थानां भयहेतुः इदं सूत्रं मंजूषायां विचारितम्। सम्प्रति अस्य पाठस्य सारः एवं रीत्या अस्ति। एतावता अस्मिन् पाठे एतत् सूत्रसम्बद्धा प्रस्तावना एवं पूर्वतने यः विषयः अधीतः तद्विचारः प्रवृत्तः। तदनन्तरम् एतत् सूत्रविषयिकः उपोद्घातः, भीत्रार्थानां भयहेतुसूत्रस्य लघु व्याख्यानम्, अस्मिन् अवसरे व्युत्पत्तिवादे कंटकादात्मानं रक्षति इत्यादौ पंचमी विभक्तेः समर्थनं, तन्मतस्य निराकरणम्, अस्य सूत्रस्य प्रत्याख्यान प्रकारः इत्यादयः अंशाः अस्मिन् सूत्रे
ವಿಸ್ತರೇಣ ವಿಚಾರಿತಾಃ ಇತಿ ಶಂ.